विचित्राशु योनिषु पुनः पुनः अनेकथा जनित्वा केनापि पुण्यकर्म विशेषण इदानीं तनं मानुष्यमण्डनं मानुष्यवर्णं प्राप्तवतः मम जन्माभ्यास्यात् जन्मः प्रभृति एतत्क्षणपर्यन्तं बाल्ये वयसि कौमारे यौवने वार्धके च जाग्रत्स्वप्ने सुषुप्ति अवस्थासु मनोवाक्काय कर्मेन्द्रिय ज्ञानेन्द्रिय व्यापारैः कामक्रोधलोभमोहमदमात्सर्यादिभिः संभावितानां ज्ञाताज्ञातकृतानां महापातकानां अतिपातकानां समपातकानां उपपातकानां सङ्गलीकरणानां मलिनीकरणानां अपात्रीकरणानां जातिभ्रमणानां एवं नवानां नवविधानां बहूनां बहुविधानां ज्ञानतः सकृत्कृतानां अज्ञानतः असकृत्कृतानां निरन्तराभ्यस्तानां चिरकालाभ्यस्तानां सर्वेषां पापानां श्री महावल्लभगणपतिस्मरणेनैव समस्त पापनिवारणार्थं कष्टादीनां निवारणार्थं विशेषतः सर्वेषां महाजनानां केशादि आपादपर्यन्त विद्यमान सकलरोगनिवारणार्थं समस्त वातज्वर पित्तज्वर कपज्वर विषज्वरादि सर्वज्वरनिवारणार्थं शरीरे वर्तमान वर्तिष्यमान समस्त दुष्टारिष्ट शान्त्यर्थं समस्तविध स्फोट विस्फोटकादि रोगनिवारणार्थं कपेन परिभ्रष्टमान वात उच्छिष्टादिगत परपीडनरोग शान्त्यर्थं कोरोना इत्यभिद रोग विनाशनार्थं सर्वेषां मर्त्यस्थानां सकलजनस्थावरजङ्गमादीनां भवरोग निवारणार्थं आरोग्य प्राप्त्यर्थं शरीरस्थित सकल आधिव्याधि निवारणार्थं आरोग्यदृढगात्रतासिद्ध्यर्थं सौख्यप्राप्त्यर्थं सर्वे जनाः पूर्णाभिषेकपर्यन्त अभिषेकपरम्पराप्राप्त्यर्थं समस्तज्वरहर प्राप्त्यर्थं आध्यात्मिक आदिदैविक आदिभौतिक तापत्रयनिवारणार्थं महाजनानां चिरञ्जीवत्वप्राप्त्यर्थं समस्तकार्यनिर्विघ्नतासिद्ध्यर्थं समस्त आपन्निवारणार्थं समस्त विपन्निवारणार्थं श्री महावल्लभगणपति परिपूर्णकृपाकटाक्षसिद्ध्यर्थं विशेषतः भानुवासरपुण्यकाले महावल्लभगणपति अभिषेकपूजां करिष्ये अपवुपस्पृश्य सकलीकृत्य अर्घ्यं साधयित्वा अर्घ्यजलेन महावल्लभगणपतिबिम्बम् अस्त्रेण सम्प्रोक्ष्य ओङ्गाम् अनन्तासनाय नमः ओङ्गाम् सिंहासनाय नमः ओङ्गाम् योगासनाय नमः ओङ्गाम् पद्मासनाय नमः ओङ्गाम् विमलासनाय नमः विमलासनोर्ध्वेयं ग्लां ग्लौङ्गुं महावल्लभगणपत्यासनाय नमः एकदन्तं शूर्पकर्णं गजवक्त्रं महोदरं पाशाङ्कुशतरं देवं ध्यायेत् सिद्धिविनायकम् ओङ्गं गणपतिमूर्तये नमः ओङ्गाम् विद्या